प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं स्वाहा ऋतं वच्मि सत्यं वच्मि स्वाहा अवत्वं माम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूजानमवशिष्यम् अवपश्चात्ताद् अवपरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवचोर्ध्वात्ताद् अवदोत्ताद् सर्वतो मां पाहि पाहि समन्तात् स्वाहा त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठते सर्वं जगदिदं तैलयमेष्यते सर्वं जगदिदं तय प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि स्वाहा त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं त्वं ब्रह्मभूर्भुवस्वरं स्वाहा वृणादीन् पूर्वमुच्चार्य वृणादीन् तदनन्तरं स्वारपरतरः अर्धेन्द्रसं नारेण रुद्धम् एतत्त्वमनुस्वरूपं ऋकारपूर्वरूपं ऋकारो मध्यमरूपं अनुस्वारचान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संविदा सन्धिः ऐषा गणेशविद्या गणकर्षिः विसर्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् स्वाहा एकदन्तं चतुरहस्तं पाशमङ्कुशधारिणं तदं च वरदं नस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकण्डकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूरितं भक्तानकं विनन्दें जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादोपकृतेत्पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरस्वाहा नमो प्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशाय श्रीवरदमूर्तये नमो नमः स्वाहा लक्ष्मी गणेश भगवान की जय।